इस कार्यक्रम के पुण्यार्जक हैं श्री 1008 श्री दिगंबर जैन ज्ञानोदय महा अतिशयकारी तीर्थ क्षेत्र नारेल जी अजमेर राजस्थान। श्रीपीठक्लप्ते विशदाक्षतोदय श्रीप्रस्तरे पूर्णशशाङ्ककल्पै श्रीवर्तके चन्द्रमसीति वार्तां सत्यापयन्ते श्रेयां लिखामि। ॐ ह्रीं हरं श्रीकारलेखनं करोमि। पांडुशिला को हाथ लगाएं। कनकाद्रीनिवं कम्रं पावनं पूर्णकारणं स्थापयामि परं पीठं जनिस्नाये भक्तिदा। ॐ ह्रीं श्री पीठ स्थापनं करोमि। जिनने केसर को उपयोग करें। मर सुदर्पण पीठ कुंभ ताल ध्वजा तप निवारक भूषिताग्रे वर्धस नंद जय पाठ पदाभिलेभि सिंहासने जिन भवन्त महं श्रयामि। विश्वादिषु वीरान्तान् जन्माप्तौ जिनचर्चितान् स्थापयामि अभिषेकाय भक्त्या पीठे महोत्सव। ओम ह्रीं श्री धर्मनाथ भगवान पांडुशिला पीठे सिंहासने तिष्ठ तिष्ठ तिष्ठ। हे भगवान नमोस्तु नमोस्तु नमो। कृष्ण परवर्य विधौ सुरेन्द्र क्षीराब्धिवार्यभिरपुरय कुम्भं तासां दृशानिव विभावयथार्णीयान् संस्थापये कुसुमचन्दन भूषिताग्रान् शातकुम्भ्य कुम्भोधान् क्षीराब्धिस्तु पूरितान् स्थापयामि जिनस्नाने चन्दनादिषु चर्चितान्। ॐ ह्रीं चतुष्कोणेषु चतुष्कलश स्थापनं करोमि। अर्घ लें। निर्भर सुर परमादिगानै वदित्रपुर जय कला प्रशस्तै उद्गीयमान जगति पतिकीर्तिमेनां पीठस्थलीं वसुविधार चर्योल्लसामि। ॐ ह्रीं पीठिताय जिनाय अर्घं निर्पामति स्वाहा। ह्रीं श्रीं क्लीं ऐं अर्हं वं मं हं शं तं पं वं वं मं मं हं हं शं शं तं तं पं पं झं झं झीं झीं छीं छीं द्रां द्रां ध्रीं ध्रीं द्रावय द्रावय नमोरुते भगवते श्रीमते पवित्रतर्जनचति स्वाहा। तीर्थोत्तम भवैनीरै क्षीरवादरूपकै स्नप्यामि सुजन्माप्तान् जनान् सर्वार्थ सिद्धितान्। ॐ ह्रीं श्री विश्वादि वीरान्तान् जलिन स्नापमिति स्वाहा। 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 सकल भुवननाथं तव जनेन्द्रं सुरेन्द्रै रविष्माप्तं स्नातकं स्नाप्य यद्विश्वारामिदला प्रधातु भुक्ति सन्मुक्ति लक्ष्मी। ॐ ह्रीं श्री विश्वादि वीरान्तान् जलिन स्नापमिति स्वाहा। ॐ ह्रीं श्री विश्वादि वीरान्तान् जलिन स्नापमिति स्वाहा। ह्रीं श्रीं क्लीं ऐं अर्हं वं मं हं शं तं पं वं वं मं मं हं हं शं शं तं तं पं पं झं झं झीं झीं छीं छीं द्रां द्रां द्रीं द्रीं द्रावय द्रावय पापं खंडे खंडे जय जय दय दय पच पच पाचे पाचे। ॐ नमो रं झं झीं छीं हं श झं वं ह्रा या श छां छीं छूं छे छै छौं चौं छों छं छा छीं ह्रां ह्रीं ह्रूं ह्रीं ह्रौं ह्रों ह्रौं ह्रं ह्रा द्रां द्रीं द्रावय द्रावय नमोरुते भगवते श्रीमते ठाठ। अस्माकं भारतवर्ष में जितने आचार्य मुनियार का छुल्लक छुल्लिका संघ है समस्त आरोग्यार्थम श्रीरस्तु वृद्धिरस्तु तुष्टिरस्तु पुष्टिरस्तु शांतिरस्तु कांतिरस्तु कल्याणमस्तु स्वाहा। एवं अस्माकं कार्यसिद्ध्यार्थं सर्वगुणार्थं श्रीमद्भगवत अर्ह सर्वक परमेष्टि परम पवित्राय नमो नमः। अस्माकं श्रावक श्रेष्ठ श्रीमान कुलदीप जी, ममता जी, कमल जी, सुमन जी, हरीश जी, प्रमिला जी, विपुल जी, नेहा जी, अभिषेक जी, भावना जी, न्यान जी, आसना जी, समस्त ठकुरिया परिवार। परिवार अजमेर के लिए मंगल शुभकामना। श्रेष्ठ भूपेन जी, मनीषा जी, विवाह वर्षगांठ की मंगलमय शुभकामना। योगेश जी, मनीष जी, दरबीज जी, मोहन जी, पांड्या परिवार अजमेर के लिए मंगलमय शुभकामना। श्रेष्ठ जनेन्द्र जी, सीमा जी, सजल जी, प्रिया जी, जिज्ञासु जी, नंदिनी जी, दमोह परिवार के लिए मंगल शुभकामना। श्रेष्ठ प्रकाश चंद जी, संतोष रानी जी, अनिल जी, विमलेश जी, प्रियंका जी, आदित्य जी, केसली परिवार के लिए मंगल शुभकामना। श्रेष्ठ राजेश जी, रश्मि जी, रचित जी, आदि जी, संभव जी, अक्षत जी, समस्त परिवार मेरठ के लिए मंगलमय शुभकामना। श्रेष्ठ ब्रह्मचारी जयमाला जी, श्रीमान चक्रेश जी, अक्षय जी, अनु जी, मोहित जी, दीप्ति जी, नेहा जी, पुलकित जी, समस्त परिवार दिल्ली के लिए मंगलमय शुभकामना। श्रेष्ठी पदम कुमार जी, आशा जी, मनीष जी, श्वेता जी, गौरांशी जी, हिमांशी जी जैन दिल्ली परिवार के लिए मंगलमय शुभकामना। श्रीमान मीना जी, सुनीता जी, सुषमा जी, समस्त परिवार के मंगल शुभकामना। मोनिका जी, राहुल जी, छावड़ा परिवार मुंबई भिवंडी निवासना। पुनीत कुमार जी, विनीत कुमार जी, तनिष्का जी, कनिष्का जी, कार्तिका जी, मकरोनिया सागर निवासना। बीना जी, काजल जी जैन दिल्ली निवासना। प्रभा रानी जी जैन भजनपुरा दिल्ली निवासना। सुमित जैन पुत्र वैभव जैन, अचल जैन प्रीति दिल्ली निवासना। स्वर्गीय अरविंद जी की स्मृति में ममता जी, अजीत जी, विपिन जी, मीना जी, साक्षी जी, बनवार जिला दमोह निवासना। पूरे परिवार के लिए मंगल शुभ। शांति भट्टारक पाद प्रसादात सद्धर्म श्री बलायु आरोग्यैश्वर अभिवृद्धिरस्तु। सद्धर्म सस्य परस्वर्ग प्रसन्तुना। ओम वृषभाद श्री वर्धमान पर्यंता चतुर्विंशत अरंत भगवंता सर्वज्ञ परमंगल नाम दिया। समस्त सांध्यार परिवार मित्र सिद्ध्यंत तन्वन्तु। सद्धर्म का मित्र सिद्धिं प्रच्छन्तुना। ओम नमरते भगवते श्रीमते श्रीमद वासिधंगराय श्रीमद रत्नातरूपाय दिव्य तेजमूर्तय प्रभा मंडल मंडिताय द्वादश गण सहिताय अनंत चतुष्टय सहिताय समोसण केवल ज्ञान लक्ष्मी शोभिताय अष्टादश दोषरिताय षट्चत्वार गुण सहिताय परमेष्टि परम परिताय सम्यक ज्ञान स्वयं सिद्धाय बुद्धाय परमात्मा ने परम सुखाय त्रिलोक मही व्याप्ताय अनंत संसार चक्र परिवर्तनाय अनंत ज्ञान दर्शन भी सुखदाय त्रिलोक वशंकराय सत्य ज्ञानाय ब्रह्मणाय भरत फला मंडल मंडिताय ऋषि आरिका श्रावक श्राविका प्रमुख चतुर संगोपसर्ग विनाशनाय घाती कर्म शंकराय वज्राय अस्माकं श्रावक श्रेष्ठ श्रीमान कुलदीप जी, ममता जी, कमल जी, सुमन जी, हरीश जी, प्रमिला जी, विपुल जी, नेहा जी, अभिषेक जी, भावना जी, न्यान जी, आसना जी, समस्त ठकुरिया परिवार अजमेर के लिए मंगल। श्रेष्ठी भूपेन जी, मनीषा जी, विवाह वर्षगांठ की मंगलमय शुभकामना। योगेश जी, मनीष जी, दरबीज जी, मोहन जी, पांडे परिवार अजमेर के लिए मंगल शुभकामना। श्रेष्ठी जनन जी, सीमा जी, सजल जी, प्रिया जी, जिज्ञासु जी, नंदिनी जी, दमोह परिवार शुभकामना। श्रेष्ठी प्रकाशन जी, संतोष रान जी, अनिल जी, विमलेश जी, प्रियंका जी, आतिश जी, केसरी परिवार शुभकामना। राजेश जी, रश्मि जी, रचित जी, आदि जी, संभव जी, अक्षय जी, समस्त परिवार मेरठ के लिए शुभकामना। श्रेष्ठी ब्रह्मचैली जयमाला जी, श्रीमान चक्रेश जी, अक्षय जी, अनु जी, मोहित जी, दीप्ति जी, नेहा जी, पुलकित जी, दिल्ली परिवार शुभकामना। श्रेष्ठी पदम कुमार जी, आशा जी, मनीष जी, श्वेता जी, गौरांशी जी, हिमांशी जी, दिल्ली परिवार में शुभकामना। श्रेष्ठी श्रीमान अशोक कुमार जी, श्रीमती शकुंतला जी, अंजलि, कृतिका जी, अंशुल जी, अपूर्व जी, आर्या जी, आर्यांश जी, समस्त पहाड़िया परिवार अजमेर के लिए मंगलमय शुभकामना। एएस कंप्यूटर इंस्टीट्यूट परिवार के लिए बहुत बहुत मंगल से। विक्रम जी जैन बेंगलुरु आरोग्यातम शीर्षातम समस्त प्रकार की विघ्न बाधन है। विक्रम जी, मीना जी, सुनीता जी, सुषमा जी, समस्त परिवार की मंगल शुभकामना। मोनिका जी, राहुल जी, छावड़ा परिवार मुंबई निवासना। पुनीत जी, विनीत जी, तनिष्का जी, कनिष्का जी, कार्तिका जी, मकरोनिया सागने, बीना जी, काजल जी, दिल्ली निवासना। परहोरानी जी जन भजनपुर दिल्ली निवासना। सौमित जी पुत्र वैभजन अंचल जन समस्त परिवार प्रीति विहार दिल्ली निवासना। अरविंद जी किस्मती में ममता जी, अजीत जी, विपिन जी, मीना जी, साक्षी जी, समस्त परिवार बनवार जिला दमोह निवासना परिवार के लिए मंगल शुभकामना। व्याधिम घिनंतु व्याधिम घिनंतु व्याधिम घिनंतु। श्री जिन अभिषेक पुदास्माकं सेवका नाम सर्व दोष रोग शोक भय पीड़ा विनाशनम भवतु। ओम नमरते भगवते प्रक्षिणा से दोष कर्मशाय दिव्य तेज मूर्तये नमः। श्री शांति नाशना शांति कराय, सर्व विघ्न विनाशनाय, सर्व गोपमित विनाशनाय, सर्पर्क छत्रपद्र विनाशनाय, सर्वरिष्ट शांति कराय। ओम ह्राम ह्रीं ह्रूं ह्रौं राशि नमः। मम सर्व विघ्न शांतिं कुरु कुरु मस तुष्टिं कुरु कुरु मस पुष्टिं कुरु कुरु स्वाहा। मम कामं रति कामं वली कामं क्रोधं पापं वैरं च अग्निवायु भयं सर्व शत्रु विघ्नं सर्वोपसर्गं सर्व विघ्नं सर्व राजभयं सर्व चोर दुष्ट भयं सर्व सिंहादि भयं सर्व ग्रह भयं सर्व दोष व्याधिं डामरं च सर्व परमंत्रं सर्व आत्मघातं परघातं च सर्व शूल रोगं कुक्षि रोगं अक्षि रोगं शिरो रोगं जर रोगं हृदय रोगं मधु रोगं कन रोगं फंगस रोग कैंसर रोग लंपी रोगं समस्त रोगं च सर्व नरमारे सर्व गजस्स गो महिष्वारे सर्व वासधान विचत गल पत्र पुष्प फलवारे सर्व राष्ट्रवारे सर्व कुरूर वैताल साकनी डाकनी भयारे सर्व वेद नियम सर्व मोह नियम सर्व वासवारे अस्माकं समस्त सांध्यारा परिवार के लिए मंगल शुभकामना। श्रेष्ठ कुलदीप जी, ममता जी, कमल जी, सुमन जी, हरीश जी, प्रमला जी, विपुल जी, नेहा जी, अभिषेक जी, भावना जी, न्यान जी, आसना जी, समस्त ठकुरिया परिवार शुभकामना। श्रेष्ठ भूपेन जी, मनीषा जी को विवाह वर्षगांठ की मंगलमय शुभकामना। योगेश जी, मनीष जी, दरबीज जी, मोहन जी, पांड्या परिवार अजमेर के लिए मंगल श्री जनन जी, सीमा जी, सज्जल जी, प्रिया जी, जिज्ञासु जी, नंदिनी जी, दमोह परिवार शुभकामना। प्रकाशन जी, संतोष रानी जी, अनिल जी, बिमलेश जी, प्रियंका जी, आदित्य जी, केशली पर शुभकामना। राजेश जी, रश्मि जी, रचित जी, आदि जी, संभव जी, अक्षय जी, समस्त परिवार मेरठ के लिए शुभकामना। ब्रह्मचंडी जयमाला दीदी जी, चक्रेश जी, अक्षय जी, अनु जी, मोहित जी, दीप्ति जी, नेहा जी, पुलकित जी, समस्त परिवार के लिए मंगल। पदम कुमार जी, आशा जी, मनीष जी, श्वेता जी, गौरांशी जी, हिमांशी जी, दिल्ली परिवार के लिए मंगल शुभकामना। विक्रम जी जन बेंगलोर आरोग्यता समस्त तीर्थरक्षक समस्त गौरक्षक समस्त विधानकर्ता परिवार के लिए मंगल शुभकामना। जिनका जन्मदिन उनके लिए शुभकामना। विवाह वर्षगांठ वाले परिवारों के लिए मंगल शुभकामना। जिनके परिवार को रोगी दुखी किसी प्रकार से कष्ट में शीघ्र स्वास्थ्य लाभ की मंगल शुभकामना। जो भी टीवी और व्हाट्सएप के माध्यम से ज्ञानोदय की शानदार देखते हैं समस्त परिवार के लिए बहुत बहुत मंगलमय शुभकामना। अशुभ करंजन दुखानी, अशुभ करंजन दुखानी, अशुभ करंजन दुखानी, दुष्ट धन कृतान मंत्र तंत्र दृष्टि मिष्टि छल छिद्र दोषान सर्व दुष्ट देव दाना भिन्न नह सिंह अंग्रिकृत दोषान सरष्टकुली नागजनित विस्व्यानि परिस्तावर जंगम वृश्चिक सर्पाधिकृत दोषान स्नेहपति दोषान शत्रुवाटन विद्वेषन मोहन वसीकरण दोषान ओम ह्रीं असभ्य स्थिति दिगंबरजन ज्ञानोदिति छिन्नाली से प्रसिद्धार्थम जगत प्रसिद्धार्थम समस्त निर्माण कारण सनन संपन्नार्थम चक्रम विक्रम सत्य तेजो बल सौरभ शांति पूरा पूरा सर जीवानंदन सर जनानंदन सर भव्यानंदन सर गोकुलानंदन सर राजानंदन सर ग्राम नगर खेट करवट मट्ट पत्तन संभानंदन सर्वानंदनम कुरु कुरु स्वाहा। यस सुखम त्रिश्लोकेषु व्याधि वृषम वर्जतम अभ्यम चरोगे सस्त्रस्तु विदयते श्री शांतिरस्तु श्रीमस्तु जयोस्तु नित्यम आरोग्यमस्तु। समस्त शानदार परिवार के लिए मंगलमय शुभकामना। तुष्टिरस्तु पुष्टिरस्तु समृद्धिरस्तु कल्याणमस्तु सुखमस्तु अभिवृद्धिरस्तु दीर्घायुरस्तु कुल गोत्र धन्दानि सदा सन्तु सद्धर्म श्रीवलायु आरोग्यश्वर अभिवृद्धिरस्तु। ओम ह्रीं श्रीं क्रीं ऐं मर्मस्य अवसना विद्याण वृताणं रम सर्व शांतिं कुरु कुरु स्वाहा। ओम ह्रीं श्रीं क्रीं ऐं मर्मस्य अवसना विद्याण वृताणं रम सर्व शांतिं कुरु कुरु स्वाहा। ओम ह्रीं श्रीं क्रीं ऐं मर्मस्य अवसना विद्याण वृताणं रम सर्व शांतिं कुरु कुरु स्वाहा। ओम ह्रीं श्रीं क्रीं ऐं मर्मस्य अवसना विद्याण वृताणं रम सर्व शांतिं कुरु कुरु स्वाहा। ओम ह्रीं श्रीं क्रीं ऐं मर्मस्य अवसना विद्याण वृताणं रम सर्व शांतिं कुरु कुरु स्वाहा। ओम ह्रीं श्रीं क्रीं ऐं मर्मस्य अवसना विद्याण वृताणं रम सर्व शांतिं कुरु कुरु स्वाहा। ओम ह्रीं श्रीं क्रीं ऐं मर्मस्य अवसना विद्याण वृताणं रम सर्व शांतिं कुरु कुरु स्वाहा। आयुर्वल्लिविलासं सकल सुख फलिदल्पं धीरं वीरं सुरुचित कीर्तिं सिद्धिं वृद्धिं समृद्धि प्रतिदुद्धचै प्रतापं कांतिं शांति समाधि वृतुता जगमाम उत्तमां शांतिधारा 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 संपूजिकानां प्रतिपालकनमिति इंद्र समान तपोधनानं देशस्य राष्ट्र पुरस्य राज्ञ करोतु शांति भगवत जिनेन्द्र करोतु शांति भगवत जिनेन्द्र करोतु शांति भगवत अंतनाथ मुर्शिदनाथ भगवान की जय। छत्र पे हाथ लगाओ। छत्र भाति शशांक कांत मुच्चस्ततं स्थिगत भानुकर प्रतापम मुक्ता फल प्रकर जाल बिभ्रद शोभम प्रख्यापय स्त्रिजगता परमेश्वरत्वम। ओम ह्रीं अष्ट प्रातिपदिक छत्रत्रम स्थापयामि। चमर लगाओ। कुंदावदात चल चामर चारु शोभम विभ्राजते तब बपु कल धौत कांतम उच्च शशांक शुचि निर्झर वारि धारे मुच्चस्तटम सुरगिरेर्विषात गौमम। ओम ह्रीं अष्ट प्रातिपदिक चमरदम स्थापयामि। नीचे जाओ आप लोग। पानीय चंदन षदक्षत पुष्प पुंजय नैवेद्य दीपक शुदो फल ब्रजेन कर्माष्टक क्रथन भीरम अनंत शक्ति संपूजयामि महिषां महिषा निधानम। ओम ह्रीं अभिषेकांते वृष्वादि विरंतेभ्यो अनर्घ पद प्राप्ताय अर्घम निर्पामते स्वाहा। पुष्पाणि जयशोधबनी कृता च सिद्धोच्चदाश्च भव दुःख महागदानम सद्भव्य जनित पंक कवंद कल्प यूयं जिना सतत शांति करा भवन्तु। ओम ह्रीं अभिषेकांते शांत्यार दिव्य पुष्पांजलि छिपामि। भाव सहित सिर नाय कहूँ कांड निर्वाण की भाषा सुगम बनाए। अष्टपद आदि सुर स्वामी बांस पूज चंपापुर नामी नेमिनाथ स्वामी गिरनार बंदो बाब भगत उरदार। चरम तिथंकर चरम शरीर पावापुर स्वामी महावीर शिखर समेत जिनेश्वर 20 भाव सहित वंदो निषदी। वरदत्ता दुरिंद मुनि सायर दत्त याद गुण नगर तार बर मुनि उड़ गोड़े बंदो भाव सहित कर जोड़े। सिर गिरनार शिखर विख्यात कोड़ी 72 अरसौ 7 शंभु प्रदम्न कुमार दोय भाई अनुरुद्ध आदि नमो तश पाए। रामचंद्र के सुत देवे लाड़े नरेंद्र आदि गुण दे 5 कोड़ि मुनि मुक्त मजार पावा गिर बंदो निर्धार। पांडव 3 द्रविण राजान 8 कोड़ि मुनि मुक्ति पयान श्री शत्रुंजय गिर के शीश भाव सहित बंधो निषदी। जे बलभद्र मुकत में गए 8 कोड़ि मुनि और भय श्री गज पंत कर सुविशाल तिनके चरण नमो तिहुका। राम हणु सुग्रीव सुडील गवय गवाक नील महानील। कोरि 99 मुक्ति पयान तुंगी गिरि बंदो धर नागर से ते बंदो त्योवनपति। रावण के सुत आदि कुमार मुक्ति गए रेवा तटसार कोटि पंच लाख 50 ते बंदो धरि परम हुलास। रेवा नदी सिद्ध वर कोट पश्चिम दिशा देह चैतो चक्री 10 काम कुमार उड़कोड़ी बंदो भव पार। वरवाणी वर्ण सुचंग दक्षिण दिश गिर चूल उतंग इंद्रजीत अर कुंभ जुकर्ण ते बंदो भव सायर तन। सुवर्ण बद्य आदि मुनि चार पावा गिरवर शिखर मजा चेल नदी तीर के पार मुक्ति गए बंदो नितता। फल होड़ी बड़ गाम अनूप पश्चिम दिशा द्रोण गिर रूप गुरुदत्तादि मुनीश्वर जहाँ मुक्ति गए बंदो नितता। बाल महावाल मुनि दो नागित कुमार मिले त्रिहो श्री अष्टापद मुक्ति मजा ते बंदो नित सुरत सभा। अचलापुर की दिश ईशान तहाँ राय तिनके चरण नमो चितलाय। पंचस्थल बन के डिग हो पश्चिम दिश 16 कोटि सला मुनि कोटि प्रमाण बंदन करऊँ जोग जुगवा समाव शरण श्री पास दिन रेसंदे गिरि नयनान वरदाता दो पंच ऋषिरा ते बंदो नित धर्म जिया। मथुरापुर पवित्र योद्धा जम्बू स्वामी जी निर्वा चरम केवले पंचम का ते बंदो नित धर्म जिया। तीन लोक की तीरथ जान पत बंधन की जेता मन बच काय सहित सिर नाय वंदन करके भविक गुणगाय। संवत 70 अश्विन सुद दशमी सुविशाल भैया वंदन करहित काल। जय निर्वाण कांड गुणमा जय निर्वाण कांड गुणमा जय निर्वाण कांड गुणमा। ऐसे श्री चंदापुर भगवान के चरणों में नमोस्तु करते हुए उनके चरणों में बारंबार प्रणाम नमोस्तु। महामोक्ष कल्याण आपका नमो जोड़ कर हाथ प्रभु, और नहीं कुछ मुझे चाहिए रहूं आपके साथ प्रभु। फागुन शुक्ला सप्तमी के दिन ललित कूट से मुक्त हुए, कर्म नाष्ट कर सिद्ध क्षेत्र में मुक्ति रमा से युक्त हुए, मुक्ति रमा से युक्त हुए, मुक्ति रमा से युक्त हुए। ओम ह्रीं फागुन शुक्ल सप्तम्याम मोक्ष मंगल मंडिताय देवादिदेव श्री चंद प्रभ जनेन्द्राय अनर्घ प्रप्ताय निर्वाण कल्याण प्राप्ति निर्वाण लाडू समर्पयामि ते स्वाहा। इस कार्यक्रम के पुण्यार्जक थे श्री 1008 श्री दिगंबर जैन ज्ञानोदय महा अतिशयकारी तीर्थ क्षेत्र नारेली जी, अजमेर, राजस्थान।